गोविंदस्य शरणं शरणं प्रपद्ये। गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। आपदामहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते। श्री लक्ष्मीनारायणाभ्यो नमः। सुजीवन्दरोभ्यो नमः। सीतारामाभ्यो नमः। अरुन्धतीहिष्टाभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो शिवैष्णवेभ्यो नमो नमः। लाभस्तेषां जयस्तेषां गुणस्तेषां पराभवः। सुमुहूर्तकारणं सूर्याधिनमानां ग्रहाणामत्यन्तनिवृत्तावस्तु। आजम्यां केशवाय नमः। ओनाय नमः। ओमाय नमः। गोविन्दाय नमः। श्रीकेशाय नमः। उद्धनाभाय नमः। दामोदराय नमः। संकृष्णाय नमः। नारसिंहाय नमः। अच्युताय नमः। श्रीकृष्णाय नमः। श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्ते भूमिकारकः स्वाञ्जे शिवशोभनमूर्ते वयस्तन्दरे कलिगे प्रभाते समृद्धे वर्धवर्षे वर्धकण्डे वेददक्षिणदिग्भागे ईशान्यप्रदेशे कृष्णा गोदावरी मध्यप्रदेशे आस्मिकवारिकवर्तमाने नास्ति विश्वावसुनामसंवत्सरे उत्तरायणे वसन्त ऋतुवे चैत्रमासे नवम्यां भानुवासरे श्रीवासरे शुभवासरे शुभकर्णमनुष्ठायां शुभदेवदेव शेखरानुकुटुम्बनायकस्य सीतारामचन्द्रसहित स्तोत्रप्रसन्नाञ्जनेय स्वामी आलय प्राङ्गण सन्निधौ इन्द्रलक्ष्मी पूजान्ति करिष्ये। ओम दक्षोरावती गात विघ्नाय गात विघ्नवते नमः। देवे सुत्रस्तनः तस्तिर्मानसेभ्यः ओम जीवागवेशं नमस्पति शं चतुष्पदे ओम शान्ति शान्ति शान्तिः सहस्रशीर्षः पुरुषः सहस्राविस्तमान् तवोभिमिस्तोत्वाच्यनिष्ठाङ्गणं पुरुष एवेदकं सर्वं यद्भोगं यच्चव्यमुदाहं पुरसेनानः यदन्नेनादिरोहते कामानस्य महिमा आदोज्जागपुरुषः पादोष्या विश्वाभूतानि त्रिपादास्या अमृतं दिवे शासनासने अभि तस्मात् विराटदायका विराजो अधिपुरुषः स यातो अच्चरिक्षितः पद्मश्रेण विषा देवायज्ञमदन्तः तमयज्ञं वर्षं जातमग्रः वेदाः वेदं पुरुषं महन्तं मादिच्य गट्टि पట్టుకున్నాను వేదాహ వేదం పురుషం మహంతం మాదిత్య వర్ణంతం సస్తువారి గట్టిగా పట్టుకున్నాం